हरिकृष्णः श्रीमद्भगवद्गीता चेप्टर् नम्बर् टेन् वर्स् नम्बर् तर्टि फ़ोर् मृत्युः सर्वहरश्चाहम् उद्भवश्च भविष्यतां कीर्तिः श्रीवाक्च Smriti स्मृतिमेधा धृतिक्षमा मृत्युः सर्वहरश्चाहम् उद्भवश्च भविष्यतां कीर्तिः श्रीवाक्च नारीणा स्मृतिमेधा धृतिक्षमा मृत्युः सर्वहरश्चाहम् उद्भवश्च उद्भवस्चा भविष्यताम् श्री वाक् नारीणा स्मृति मेधा दृति क्षमा अर्थात मैं सर्वभक्षी मृत्यु हूँ और मैं ही आगे होने वालों को उत्पन्न करने वाला हूँ स्त्रियों में मैं कीर्ति श्री वाक् स्मृति मेधा धृति तथा क्षमा हूँ